మేము చేసే వీడియోస్ మీ మొబైల్ కి నోటిఫికేషన్స్ గా రావాలంటే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి। ప్రాత స్మరామి గణనాథ మనాధ బంధుం సింధూరపూర పరిశోభిత గండయుగ్మం उद्दंड विघ्न परिखंडन चंड दंडम आखंडलादि सुरनायक बृंदवंद्यम प्रातर्नमामि चतुरानन वंद्यमानम चानुकूलमखिलं च वरं ददानं तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलं गुणविभुं वरकुञ्जरास्यं अज्ञानकानन विनाशनहव्यवाहं उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयं इदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यं आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गणवक्त्रं चतुर्थकं लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं हालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रां मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं
लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। एकदन्तं महाकायं तप्तकाञ्चनसन्निभम् लम्बोदरं विशालाक्षं वन्देहं गणनायकं मौजी कृष्णार्जुनधरं नागयज्ञोपवीतिनं बालेन्दुशकलं मौले वन्देहं गणनायकम्। चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं कामरूपधरं देवं वन्देहं गणनायकम्। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देहं गणनायकम्। मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देहं गणनायकम्। यक्षकिन्नर गन्धर्व सिद्ध विद्याधरै सदा भक्तप्रियं मदोन्मत्तं वन्देहं गणनायकम्। सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देहं गणनायकम्। गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्या वां धना वां भवेत्। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतु गणाध्यक्षः हालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडश
द्वारेषु विघ्नस्तस्य न जायते। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्चिदिन्द्रश्रीपदो वाणीप्रदो व्ययः सर्वसिद्धिप्रद शर्वतनयः शर्वरीप्रियः सर्वात्मकसृष्टिकर्ता देवो नेकार्चितः शिवः शुद्धो बुद्धिप्रियश्यान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः लंबोदरः शूर्पकर्णो हरिर्ब्रह्म विदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशांकुशधरश्चन्दो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरद शाश्वतकृति द्विजप्रियो वीतभयो गदी चक्रीक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चंद्रचूडामणिकांता पापहारी समाहितः आश्रितः श्रीकर सौम्यो भक्तवांछितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्द विग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतवान् स्थूलकण्ठस्वयं कर्ता सामघोषप्रियः वरः स्थूलतुण्डो ग्रणीर्धीरो वागीशसिद्धिदायकः दूर्वा बिल्वप्रियो व्यक्तमूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुखमाननः स्वलावण्यसुधासारज्जितमन्मथविग्रहः समस्तजगदाधारो मायामूषकवाहनः हृष्टस्तुष्टप्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशते नैवं नाम्ना विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैः बिल्वपत्रैः पुष्पैर्वाचन्दनाक्षतैः सर्वां कामानमाप्नोति सर्वविघ्नैः प्रमुच्यते। विघ्नेश विघ्नजयखण्डन नामधेय श्रीशङ्करात्मज सुराधिप वन्द्यपाद दुर्गा महाव्रत हलाखिल मङ्गलात्मन् विघ्नं ममापहर सिद्धिविनायकत्वम् सत्
पद्मराग मणिवर्ण शरीर कांति श्री सिद्धि बुद्धि परिचर्चित कुंकुम श्री दक्षस्तने वलयिताति मनोज्ञ शुंडो विघ्नं ममापहर सिद्धि विनायकत्वं पाशांकुशाब्ज परशुंच दधच्चतुर्भिर्दोर्भिश्च शोणकुसुमस्रगुमांगजात सिंदूरशोभित ललाट विधुप्रकाशो विक्रम ममापहर सिद्धि विनायकत्वं कार्येषु विघ्नजय भीत विरिञ्चि मुखे संपूजितः सुरवरैरपि मोदकादिः सर्वेषु च प्रथममेव सुरेषु पूज्यो विघ्नं ममापहर सिद्धि विनायकत्वं शीघ्रांजनस्कलन तुंगमूर्ध्वकंठ स्थूलेन्दुरुद्रगणहासित देवसंघः शूर्पश्रुतिश्च पृथुवर्तुलतुंगतुंडो विघ्रं ममापहर सिद्धि विनायकत्वं यज्ञोपवीत पदलंभित नागराजो वृक्षराजः भक्ताभयप्रद दयालय विघ्नराजः विघ्नं ममापहर सिद्धि विनायकत्वं सद्रत्नसारततिराजित सक्किरीटः कौस्तुम्भ चारुवसनद्वय ऊर्जितश्रीः सर्वत्र मंगलकर स्मरणप्रतापो विघ्नं ममापहर सिद्धि विनायकत्वं देवांतकाद्य सुरभीत सुरार्तिहर्ता त्रिभुवनेश कुमार बंधो विघ्नं ममापहर सिद्धि विनायकत्वं विघ्नं ममापहर सिद्धि विनायकत्वं Thank you.
गणेश्वरो गणक्रीडः गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डः गजवक्त्रो महोदरः लंबोदरो धूम्रवर्णः विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धः विघ्नराजो गजाननः भीमप्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बशम्बरशम्भुः लम्बकर्णो महाबलः नन्दनालम्पटो भीमः मेघनाथो गणञ्जयः विनायको विरूपाक्षो धीरशूरो वरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षः उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धसिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटंकटो राजपुत्रः शालकः सम्मितोमितः कूष्माण्डसामसम्भूतिः दुर्जयो धुर्जयो जयः भूपतिर्भुवनेशानो भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखः विश्वरूपो निधिर्घृणिः कविकवीनां ऋषभः ब्रह्मण्यो ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिः निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यकः करहतिध्वस्तसिन्धु सलिलोपूषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिदः कुलपालनः किरीडी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहत दैत्यश्रीः पादाहतिजितक्षितिः सद्यो जातः स्वर्णभुजः मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रहसनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चित्राङ्गश्यामदशनो भालचन्द्रचतुर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिध्वजी देवदेवः स्मरप्राणदीपको वायुकीलकः विभश्चिद्वरदो नादोन्नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्राजीनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुको वघ्नः शम्भुहास्यभूः शम्भुतेजः शिवाशोकहारी गौरीसुखावहः उमाङ्गमलजो गौरीतेजो भूः स्वर्धुनी भवः यज्ञकायो महीनादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्ध्ना ककुप्श्रुतिः ब्रह्माण्डकुम्भचिद्व्योम फालः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कः सोमदृक् गिरीन्द्रैकरदो धर्मः धर्मिष्ठो सामबृंहितः ग्रहर्क्षदशवो वाणी जिह्वो वासवनासिकः कुलाचलांससो मार्क खण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीकोतारकानखः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभिः श्रीहृदयो मेरुकृष्णोर्नवोदरः कुक्षिस्थयक्षकन्धर्व रक्षः किन्नरमानुषः पृथ्वीकटिः सृष्टिलिङ्गः शैलो रुद्रस्रजानुकः पातालजङ्घो मुनिपात् कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलः हृदयालननिश्चलः हृत्पद्मकर्णिकाशाली वियत्केलिसरोवरः सद्भक्तध्याननिगडः पूजावारी निवारितः प्रतापी कश्यपस्सुतः गणपो विष्टपी बली यशस्वी धार्मिकः सोजाः प्रमथप्रमथेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थः रत्नसिंहासनाश्रयः तीव्राशिरोधृतपदः ज्वालिनीमौलिलालितः
नंदानंदित पीठश्री भोगदाभूषितासन सकामदायिनी पीठ स्फुरदुग्रासनाश्रय तेजोवती शिरोरत्नम सत्यानित्यावतंसित सविघ्ननाशिनी पीठ सर्वशक्त्यांबुजालय लिपिपद्मासनाधार वन्निधामत्रयालय उन्नत प्रबदो गूढ गुल्फ संवृत्त पाष्णिक पीनजंघ शिष्टजानु स्थूलो रुप्रोन्नमत्कटि निम्ननाभिस्थूलकुक्षी पीनवक्षा बृहद्भुज पीनस्कंधो कंपुकंठो लंबोष्ठो लंबनासिक भग्नवामरदस्तुंग सव्यदंतो महाहनु ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तवकाकारतुम्भाग्रः रत्नमौलिर्निरंकुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटको सर्पग्रैवेयकांगदः सर्पकक्ष्योदराबन्धः सर्पराजोत्तरीयकः रक्तो रक्तांबरधरः रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरः रक्तताल्वोष्ठपल्लवः श्वेतः श्वेतांबरधरः श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरवीजितः सर्वावयवसंपूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमंगलमांगल्यः सर्वकारणकारणः सर्वदैककरः शार्ङ्गी बीजापूरगदाधरः इक्षुचाबधरशूली चक्रपाणी सरोजभृत् पाशीधृतोत्पलः शाली मंजरीभृत् स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रवान् मुद्गरायुधः पूर्णपात्री कंबुधरः वित्रिताली समूहकः मातुलिंगधरः चूतकलिकाभृत्कुठारवान् पुष्करस्थस्वर्णखटी पूर्णरत्नाभिवर्षकः भारती सुंदरीनाथः विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोहरः रमा रमेश पूर्वांगः दक्षिणो मा महेश्वरः महीवराह वामांगः रतिकंदर्प पश्चिमः आमोद मोद जननः स्वप्रमोद प्रमोदनः समेधित समर्थश्री बुद्धि सिद्धि प्रवर्तकः दत्त सौमुख्य सुमुखः कांति कंदलिताश्रयः मदनावत्याश्रितांघ्री कृत वैमुख्य दुर्मुखः विघ्न संपल्लवोपघ्न सेवो निद्र मदद्रवः विघ्न कृन्निघ्न चरणः द्राविणी शक्ति सत्कृतः तीव्र प्रसन्न नयनः ज्वालिनी पालनैकदृक् मोहिनी मोहनो भोगदायिनी कांतिमंडितः कामिनी कांतवक्त्रश्रीः अधिष्ठितवसुंधरः वसुंधरा मनोमोद महाशंखनिधि प्रभुः नमद्वसुमतीमौली महापद्मनिधि प्रभुः सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः ईशानमूर्था देवेन्द्रशिखा पवननन्दनः अग्रप्रत्यग्रनयनः दिव्यास्त्राणां प्रयोगवित् ऐरावतादि सर्वाशावारणावरणप्रियः वज्राद्यस्त्रपरीवारः गणचण्डसमाश्रयः जया जय परीवारः विजया विजयावहः अजिदार्चितपादाब्जः नित्यानित्यवतंसितः विलासिनी कृतोल्लासा शौंडी सौंदर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति निषेवितः सुभगा संश्रितपदः ललिता ललिताश्रयः कामिनी कामनः काममालिनी केलिलालितः सरस्वत्याश्रयो गौरी नंदनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः रौद्री मुद्रितपदाब्जः हुम्बीजस्तुंगशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासा मधुघूर्णितलोचनः
उच्छिष्ट गण उच्छिष्ट गणेशो गणनायक सार्वकालिक संसिद्धिः नित्यशैवो दिगंबरः अनपायो अनंतदृष्टिः अप्रमेयोऽन्तरामरः अनाविलो प्रतिरथो ह्यच्युतो मृतामक्षरः अप्रतर्क्योक्षयोज्ययो अनाथश्चानामयः अमोघसिद्धिरद्वैतो अघोरो प्रतिमाननः अनाकारोऽब्धिभूम्यग्नि बलघ्नो व्यक्तलक्षणः आधारपीठ आधार आधाराधेयवर्जितः आघुकीर्तन आशापूरक आघुमहारथः इक्षुसागरमध्यस्थः इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीः इक्षुचापनिषेवितः इन्द्रगोपसमानश्रीः इन्द्रनीलसमद्युतिः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः इन्द्रप्रिय इडाभागः इडाधाम्नेन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशानः ईशानसुतईतिः ईशानत्रयकल्पान्तः ईहामात्रविवर्जितः उपेन्द्रवुडुभृमौलिः उण्टेरकब्बलिप्रियः उन्नताननबुत्तुङ्गः उदारत्रिदशाग्रणिः ऊर्जस्वानूष्मलमदः ऊहापोहदुरासदः ऋग्यजुस्सामसम्भूतिः ऋद्धिसिद्धिप्रवर्तकः ऋजुचित्तैकसुलभः ऋणत्रयविमोचकः लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषां लुप्तश्रीर्विमुखार्चानां लूताविस्फोटनाशनः एकारपीठमध्यस्थः एकपादकृतासनः एजिताखिलदैत्यश्रीः एथिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्यम् ऐहिकामुष्मिकप्रदः ऐरम्मदसमोन्मेषम् ऐरावतनिभाननः ओङ्कारवाच्यवोङ्कारः ओजस्वानौषधीपतिः औदार्यनिधिरौद्धत्य धुर्यौन्नत्यनिस्वनः अङ्कुशस्सुरनागानाम् अङ्कुशस्सुरविद्विषाम् असमस्तविसर्गान्तपदेषु परिकीर्तितः कमण्डलुधरकल्पः कपर्दीकलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदा कदम्बगोलकाकारं कूष्माण्डगणनायकः कारुण्यदेहकपिलः कथकक्कटिसूत्रभृत् खर्वखड्गप्रियः खड्गखान्तान्तस्तखनिर्मलः खट्वाङ्गशृङ्गनिलयः खट्वाङ्गी खदुरासदः गुणाढ्योगः नोगस्थो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुहाब्धिस्थः गुरुगम्यो गुरोर्गुरुः घण्टाघर्घरिकामाली घटकुम्भो घटोदरः चण्डश्चण्डेश्वर सुहृत् चण्डीशश्चण्डविक्रमः चराचरपदिश्चिन्ता मणिचर्वणलालसः छन्दश्चन्दो वपुश्चन्दो दुर्लक्ष्यश्चन्दविग्रहः जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वासिंहासनप्रभुः झलझलोल्लसद्दान झङ्गारिभ्रमराकुलः टङ्कारस्फारसम्रावष्टङ्कारमणिनूपुरः ठद्वयी पल्लवान्तस्थ सर्वमन्त्रैकसिद्धिदः डिण्डिमुण्टो डाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढौकोढुण्डिविनायकः तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थानः तारकस्तारकान्तकः स्थाणुस्थाणुप्रियस्थाता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानवमोहनः दयावान् दिव्यविभवः दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणदारणः दंष्ट्रालग्नद्विपकटो देवार्धनृगजाकृतिः धनधान्यपदुर्धन्यो धनदोधरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः नन्दो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योमपरं धाम परमात्मा परं पदं परात्परः पशुपति पशुपाशविमोचकः पूर्णानन्दपरा
ఆనంద పురాణ పురుషోత్తమ పద్మ ప్రసన్న నయన ప్రణత జ్ఞానమోచన ప్రమాణ ప్రత్యయాతీత ప్రణతార్తి నివారణ హలహస్త ఫణిపతి హేత్కార ఫాణిత ప్రియ బాణార్చితాంఘ్రియుగల బాలకేళి కుతూహలి బ్రహ్మ బ్రహ్మార్చిత పద బ్రహ్మచారీ బృహస్పతి బృహత్తమో బ్రహ్మపరో బ్రహ్మణ్యో బ్రహ్మవిత్ ప్రియ బృహన్నాదాగ్రచీత్కారో బ్రహ్మాండావలి మేఖల భూక్షేప దత్త లక్ష్మీక భర్గో భద్రో భయాపహ భగవాన్ భక్తి సులభో భూదిదో భూతిభూషణ భవ్యో భూతాలయో భోగ దాత భ్రూమధ్య గోచర మంత్రో మంత్రపతిర్మంత్రి మదమత్త మనోరమ మేఖలావాన్ మందగతి మదిమత్కమలేక్షణ మహాబలో మహావీర్యో మహాప్రాణో మహామనః యజ్ఞో యజ్ఞపతిర్ యజ్ఞగుప్తా యజ్ఞఫలప్రద యశస్కరో యోగగమ్యో యాజ్ఞికో యాజక ప్రియ రసో రస ప్రియో రస్యో రంజకో రావణార్చిత రక్షో రక్షాకరో రత్నగర్భో రాజ్యసుఖప్రద లక్ష్యం లక్ష్యప్రదో లక్ష్యో లయస్థో లడ్డుక ప్రియ లాన ప్రియో లాస్యపరో లాభకృల్లోక విశ్రుత వరేణ్యో వన్నివదన వంద్యో వేదాంత గోచర వికర్త విశ్వత చక్షు విధాత విశ్వతో ముఖ వామదేవో విశ్వనేత వజ్రి వజ్ర నివారణ విశ్వబంధన విష్కంభ ఆధారో విశ్వేశ్వర ప్రభు శబ్ద బ్రహ్మ శమ ప్రాప్య శంభు శక్తి గణేశ్వర శాస్తా శిఖాగ్ర నిలయ శరణ్య శిఖరీశ్వర షడ్రత కుసుమస్రగ్వి షడాధార షడక్షర సంసార వైద్య సర్వజ్ఞ సర్వభేషజ భేషజం సృష్టిస్థితి లయ క్రీడ సురకుంజర భేదన సింధూరిత మహాకుంభ సదసద్వ్యక్తిదాయక సాక్షి సముద్ర మథన స్వసంవేద్య స్వదక్షిణ స్వతంత్ర సత్య సంకల్ప సామగానరత సుఖి హంసో హస్తి పిశాచీశో హవనం హవ్యకవ్య భుక్ హవ్యో హుత ప్రియో హర్షో హృల్లేఖ మంత్ర మధ్యగ క్షేత్రాధిప క్షమాభర్త క్షమా పరపరాయణ క్షిప్ర క్షేమకర క్షేమానంద క్షోణీ సురద్రుమ ధర్మ ప్రదోర్ధద కామదాత సౌభాగ్యవర్ధన విద్యా ప్రదో విభవదో భుక్తి ముక్తి ఫలప్రద ఆభిరూపకరో వీరశ్రీప్రదో విజయప్రద సర్వశ్యకరో గర్భదోష పుత్రపౌత్రద మేధాదకీర్తిద శోకహారీ దౌర్భాగ్యనాశన ప్రతివాది ముఖస్తంభో రుష్టచిత్త ప్రసాదన పరాభిచార శమనో దుఃఖభంజనకారక లవస్త్రుడీ కళకాష్ఠ నిమేషస్తత్పర క్షణ ఘటీ ముహూర్తం ప్రహరో దివానక్తం మహర్నిశం పక్షో మాసోయనం వర్షం యుగం కల్పో మహాలయ రాశిస్తారాతిథిర్యోగో వారకరణమంశకం లగ్నం హోరాకాలచక్రం మేరు సప్తర్షయో ధ్రువ రాహుర్మందకవిర్జీవ బుధో భౌమశశీరవి కాళసృష్టిస్థితిర్విశ్వం స్థావరం జంగమం చయత్ భూరాపోగ్నిర్మరు వ్యోమహంకృతి ప్రకృతి పుమాన్ బ్రహ్మ విష్ణు శివో రుద్ర ఈశక్తి సదాశివ త్రిదశాపితర సిద్ధా యక్షారక్షాంసి కిన్నరా సాధ్యా విద్యాధరా భూత మనుష్యా పశవ ఖగా సముద్రా సరిత శైల భూతం భవ్యం భవోద్భవ సంఖ్యాపాదంజలం యోగ పురాణాని శ్రుతి స్మృతి వేదాంగాని సదాచారో మీమాంసా న్యాయ విస్తర ఆయుర్వేదో ధనుర్వేదో గాంధర్వం కావ్యనాటకం వైఖానసం భాగవతం సాత్పదం పాంచరాత్రకం శైవం పాశుపతం కాళముఖం భైరవశాసనం శాక్తం వైనాయకం శౌరం జైనమార్హత సంహిత సదసద్వ్యక్తమవ్యక్తం సచేతనమచేతనం బంధో మోక్షసుఖం భోగో యోగ సత్యమణుర్మహాన్ స్వస్తి హంఫట్ స్వథా స్వాహా శ్రౌషడ్వౌషడ్వషణ్ణమః జ్ఞానం విజ్ఞానమానందో బోధ సంబిచ్చమోయమః ఏక ఏకాక్షరాధార ఏకాక్షర పరాయణః ఏకాగ్రధీరే కవీర ఏకానేక స్వరూపధృక్
द्विरूपो द्विभुजो द्विक्षो द्विरदो द्विपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिगः त्रिधा मातृकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादि त्रिशक्तिशस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तः चतुरात्मा चतुर्मुखः चतुर्विधोपायमयः चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्ति परिवृत्तिप्रवर्तकः चतुर्थी पूजनप्रीतः चतुर्थी तिथिसंभवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्यकृत् पञ्चाधार पञ्चवर्ण पञ्चाक्षरपरायणः पञ्चताल पञ्चकरः पञ्चप्रणवभावितः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्ष्यप्रियः पञ्चबाण पञ्चशिवात्मकः षट्कोणपीठ षट्चक्रधामा षड्ग्रन्थिभेदकः षड्ध्वध्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्तर्कदूरषट्कर्म निरतः षट्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखद सप्तर्षिगणमण्डितः सप्तच्छन्दोनिधिः सप्तहोता सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमात्रनिषेवितः सप्तच्छन्दोमोदमदः सप्तच्छन्दोमखप्रभुः अष्टमूर्तिध्येयमूर्ति अष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभूः अष्टपत्राम्बुजासनः अष्टशक्तिस्समृद्धश्री अष्टैश्वर्यप्रदायकः अष्टपीठोपपीठश्री अष्टमातृसमावृतः अष्टभैरवसेव्यः अष्टवसुवन्द्यः अष्टमूर्तिभृत् अष्टचक्रस्फुरमूर्तिः अष्टद्रव्यहविप्रियः नवनागासनाध्यासी नवनिध्यनुशासिता नवद्वारपुराधारो नवाधारनिकेतनः नवनारायणस्तुत्यो नवदुर्गानिषेवितः नवनाथमहानाथो नवनागविभूषणः नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापिविग्रहः एकादशादिभिरुद्रैः स्तुत एकादशाक्षरः द्वादशोद्दण्डदोर्दण्डः द्वादशान्तनिकेतनः त्रयोदशभिधा भिन्न विश्वदेवाधिदैवतम् चतुर्दशेन्द्रवरदः चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्याः चतुर्दशजगत्प्रभुः साम पञ्चदशः पञ्चदशी शीतांशुनिर्मलः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावास षोडशेन्दुकलात्मकः कला सप्तदशी सप्तदश सप्तदशाक्षरः अष्टादशद्वीपपतिः अष्टादशपुराणकृत् अष्टादशौषधिसृष्टिः अष्टादशविधिस्मृतः अष्टादशलिपिव्यष्टि समष्टिज्ञानकोविदः एकविंशपुमानेक विंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीश चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूति अष्टात्रिंशत्कलातनुः नमदेको न पञ्चाशन्मरुद्वर्गनिरर्गलः पञ्चाशदक्षरश्रेणि पञ्चाशद्रुद्रविग्रहः पञ्चाशद्विष्णुशक्तीश पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुः श्रेणी त्रिषष्ट्यक्षरः संश्रयः चतुष्षष्ट्यर्ननिर्णीता चतुष्षष्टिकलानिधिः चतुष्षष्टिमहासिद्धयोगिनी वृन्दवन्दितः अष्टषष्टिमहातीर्थ क्षेत्रभैरवभावनः
चतुर्नवति मन्त्रात्मा षण्णवत्यधिक प्रभुः शतानन्दः शतधृतिः शतपत्रायते क्षणः शतानीकः शतमखः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः दशसाहस्रफणभृत् हणिराजकृतासनः अष्टाशीतिसहस्राद्या महर्षिस्तोत्रयन्त्रितः लक्षाधीशप्रियाधार लक्षाधारमनोमयः चतुर्लक्षजपप्रीतः चतुर्लक्षप्रकाशितः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतिकाशः कोटिचन्द्रांशुनिर्मलः शिवाभवाद्युष्टकोटि विनायकधुरंधरः सप्तकोटिमहामन्त्र मन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणीप्रणतपादुकः अनन्तनामानन्तश्रीः अनन्तानन्तसौख्यदः। गजाननाय गांगेय सहजाय चिदात्मने नागयज्ञोपवीताय नत विघ्न विनाशिने नन्द्यादि गणनाधाय नायकायास्तु मंगलम्। इभवक्त्राय चेन्द्रादि वंदिताय चिदात्मने तुण्डाय वटवी वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मंगलम्। प्रमोदामोदरूपाय सिद्धि विज्ञान रूपिणी प्रकृष्ट पापनाशाय फलदायास्तु मंगलम्। मंगलम् गणनाधाय मंगलम् हरसूनवे मंगलम् विघ्नराजाय विघ्नहर्त्रेस्तु मंगलम्। श्लोकाष्टकमिदं पुण्यं मंगलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये।